वन्दे तं मदवारणेन्द्रवदनं मद्भागया कृतिं शुण्डादण्डसुचालनेन जगतां मायान्तरायामयान् विद्राव्यप्रणतिप्रसन्नहृदयो योऽनुक्त एव स्वयं रक्षत्यन्वहमात्मनोति विरुदं वैद्येशपुत्राभिधम्। यानि वृत्तानि अधीतानि तेषां स्मरणं कृत्वा अद्यतनीये पाठ्ये प्रविशामः। अतिधृतिः अतिधृत्यां शार्दूलविक्रीडितं सूर्याश्वैर्मसजस्तथा सगुरवः शार्दूलविक्रीडितम्। किमुदाहरणम्? आवासो विपिनायते प्रियसखी मालापि जालायते तापोऽपि श्वसितेन दावदहन ज्वाला कलापायते सापि त्वद्विरहेण हन्त हरिणीरूपायते सा कथं कन्दर्पोऽपि यमायते विरचयन् शार्दूलविक्रीडितम्। कृतिः अत्र सुवदना नाम वृत्तम् अधीतम्। ज्ञेया सप्ताश्वषड्भिर्मरभनययुता भलौगः सुवदना। उदाहरणम् प्रत्याहृत्येन्द्रियाणि त्वदितरविषयान्नासाग्रनयना त्वां ध्यायन्ती निकुञ्जे परतरपुरुषं हर्षोत्थपुलका आनन्दाश्रुप्लुताक्षी वसति सुवदना योगैकरसिका कामार्तिं त्यक्तकामाम् ननु नरकरिपो राधा मम सखी। प्रकृतिः प्रकृत्यां स्रग्धरा सुप्रसिद्धा एषा स्रग्धरा म्रभ्नैर्यानां क्रमेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम्। व्याकोशेन्दीवराभा कनककशलसत्पीतवासा सुहासा बर्हैरुच्चन्द्रकान्तैर्वलयितचिकुरा चारुकर्णावतंसा अंसव्यासक्तवंशी ध्वनिसुखितजगद्वल्लवीभिर्लसन्ती मूर्तिर्गोपस्य विष्णोरवतु जगति न स्रग्धरा हरिहारा। भद्रकम् इत्यग्रिमं वृत्तम् आकृतिः इति जात्यन्तर्गतं भवति एतत् भद्रकम्। भद्रकगीतिभिः सकृदपि स्तुवन्ति भवये भवन्तमनघम् भक्तिभरावनं रशिरसः प्रणम्य तव पादयोः सुकृतिनः ते परमेश्वरस्य पदवीमवाप्य सुखमाप्नुवन्ति विपुलम् मर्त्यभुवं स्पृशन्ति न पुनर्मनोहर सुरांगना परिवृताः। विकृतिः विकृत्यां मत्ता क्रीडा हृद्यं मद्यं पीत्वा नारीशयरसिक हृदया मत्ता क्रीडा लोलैरङ्गैर्मुदमखिल विटजन मनसि कुरुते वीतव्रीडाश्लीलालापैः श्रवण सुख सुभग सुललित वचना नृत्यैर्गीतैर्भ्रूविक्षेपैः नृत्यैर्गीतैर्भ्रूविक्षेपैः कलमणित विविध विहग कुलरुतैः। अग्रिमम् तन्वी संकृत्यां तन्वीनां भूतमुनीनैर्यतिरिह भतनास्भौ भनयाश्च यदि भवति तन्वी माधवमुग्धैर्मधुकरविरुतैः कोकिलकूजितमलयसमीरैः कंपमुपेता मलयजसलिलैः प्लावनतोऽप्यविगततनुदाः
पद्मपलाशैर्विरचितशयना देहजसंज्वरभरपरितूनैः निश्वसति सा मुहुरति परुषं ध्यानलये तव निवसति तन्वी। अतिकृतिः अतिकृत्यां क्रौञ्चपदा इति वृत्तं। क्रौञ्चपदाभ्मौ नननान्गाविषु शरवसुमुनिविरतिरिह भवेत्। क्रौञ्चपदालीचित्रिततीरा मदकलरुचा फुल्लसरोज विलासा मधुमुदित मधुपरवरभसकरी फेन विलास प्रोज्वलहासा ललितलहरि भरपुलकित सुतनुः पश्य हरेसौ कस्य न चेतो हरति तरलगतिरहिमकिरणजा। अग्रिमं भुजंग विजृंभितं हेलोदञ्चन्यञ्चत्पादप्रकटवकटनटनभरोरणत्करतालकः चारुप्रेङ्खच्चूडाबर्हः श्रुतितरलनवकिसलयस्तरङ्गितहारधृत् त्रस्यन्नाः स्त्रीभिर्भक्त्या मुकुलितकरकमलयुगं कृतस्तुतिरच्युतः पायान्नश्छिन्दन् कालिन्दी ह्रदकत निजवसति बृहद्भुजङ्ग विजृम्भितम्। एतावत्पर्यन्तम् अधीतम् अस्माभिः। अद्य उत्कृत्यामेव अपरं वृत्तमेकं पश्यामः। एतदपि उत्कृति जात्यन्तर्गतमेव भवति। तस्मात् प्रतिपादम् अत्रापि 26 अक्षराणि भवन्ति। यथा पूर्वस्मिन् वृत्ते आसीत्, पूर्वं वृत्तम् अस्माभिः पठितं भुजङ्ग विजृम्भितम्। इदमपि उत्कृत्यन्तर्गतमेव। इदानीम् अधीयमानम् एतत् किं नाम अस्य अपवाहाख्यम् इति वृत्तस्य नाम। अपवाह इति वृत्तस्य नाम। इदमपि उत्कृति जात्यन्तर्गतं। प्रतिपादम् अत्रापि 26 अक्षराणि भवन्ति। मोनाषट्सगगिति यदि नवरसरसशरयति युतमपवाहाख्यम्। अपवाहाख्यं कथं भवति? मो नाह षट् सगगिति यदि नवरसरसशरयति युतम्। कुत्र यतिः भवति? नव रस रस नाम नवानाम् अक्षराणाम् अनन्तरं नवभिः रसाः षट्, तस्मात् षड्भिः पुनः अन्येनापि संख्या गृह्यते। षड्भिः मन्मथस्य बाणानि पञ्च, तस्मात् शरशब्देन पञ्चशब्दः गृह्यते। तस्मात् कुत्र कुत्र यतिः? नवमाक्षरानन्तरं तत्रतः षडक्षराणाम् अनन्तरं तत्रतः षडक्षराणि, तत्रतः पञ्चाक्षराणि इति पादस्य अन्ते। एवं चतुर्वारम् अत्र यतिः भवति अस्मिन् वृत्ते। उदाहरणं पश्यामः। श्रीकण्ठं त्रिपुराणममृतकिरणशकलललितशिरसं रुद्रं भूतेशं हतमुनिमखमखिल भुवन नतमित चरणयुगमीशानं सर्वज्ञं वृषभगमन महिपतिकृतवलयरुचिरकरमाध्यं तं वन्दे भवभयमिदमभिमत फलवितरण गुरुमुमय्यम्। सुदीर्घं वृत्तं। तत्र गणाः कथम् आगच्छन्ति इति पश्यामः। मो नाम आदौ मगणः, श्रीकण्ठं मगणः, ततः नाः षट् नाम
षट् नगणाः आगच्छन्ति। त्रिपुर सर्वलघुः, दहन सर्वे लघवः, मामृत लघूनि, किरण लघूनि, शकल लघूनि, ललित लघूनि, एवं षट् नगणाः भवन्ति। ततः स नाम सगणः, सः अन्तगुरुः भवति। क्षीरसं स ग नाम एकः, गिति सगगिति नाम अत्र प्रथमेण गकारेण एकः गुरुः, ग इति अत्र ग इति अयं यः द्वितीयः गकारः तेन एकः गुरुः बोध्यते। नाम अन्ते गुरुद्वयं भवति इत्यर्थः। रुद्रं रुद्रं एते द्वेपि गुरूण्येव। तस्मात् मगणः, षट् नगणाः, ततः एकः सगणः, अन्ते गुरुद्वयम् इत्येव अस्मिन् वृत्ते एवं क्रमेण अक्षराणि भवन्ति। यतिः कुत्र भवति? श्रीकण्ठं त्रीणि गतानि, त्रिपुर षट् दाहानम् अत्र यतिः। यतोहि नवमाक्षरस्य अनन्तरम् एकः यतिः भवेत्। श्रीकण्ठं त्रिपुरदहन मामृतकीर्ण अत्र पुनः यतिः। शकल ललित अत्रापि यतिः। शिरसं रुद्रम् एवं पठितम्। श्रीकण्ठं त्रिपुरदहन मामृतकीर्ण शकल ललित शिरसं रुद्रम् एवं गच्छति पद्यम्। कः अर्थः? तं वन्दे अहं सर्वज्ञं श्रीकण्ठं भूतेशं परमेश्वरं वन्दे। सः कीदृशः? श्रीकण्ठः त्रिपुरदहनम् अमृतकिरण शकल ललित शिरसम्। अमृतकिरणः चन्द्रः, चन्द्रस्य शकलः, चन्द्रस्य शकलः नाम चन्द्रकलया सह युक्तः। त्रिपुरदहन अमृतकिरण चन्द्र ललित शिरसं, तस्मात् तस्य शिरः ललितं वर्तते। तादृशं ललितशिरसं रुद्रं भूतेशं हतमुनिमुखम्। मखः नाम यज्ञः। दारुकावने मुनिनां मखं सः हतवान्, तस्य नाशं कृतवान्। तस्मात् हत मुनिमखम्। अखिल भुवन नमित चरणं। सर्वैः सर्वैः अस्य नमस्कारः क्रियते इत्यतः अखिल भुवन नमित चरणयुगं नाम अस्य चरणद्वयम् अखिल भुवन नमितं भवति। अखिल भुवन नमित चरणयुगः एषः ईशानः वृषभगमनम् अहिपति कृत वलय रुचिरकरं। अस्य अयं रुचिरकरः वर्तते। अस्य करे वलयः अस्ति। सः वलयः कीदृशः? कः सः वलयरूपः? नाम अहिपतिः एव, भुजङ्गपतिः एव। भुजङ्गपतिं एषः रूपेण धृतवान् अस्ति इत्यर्थः। अहिपति कृत वलय रुचिरकरम् आराध्यं तं वन्दे भवभयभिदं। नाम भवभयं, संसारभयं यदस्ति अयं तद्भयं भिनत्ति, तस्य हन्ता एषः इत्यर्थः। अभिमत फल वितरण गुरुम्। एषः अभिमतानि यानि फलानि सन्ति भक्तानां तानि सर्वाण्यपि एषः ददाति आशुतोषी इत्यर्थः। उमया युक्तं तादृशम् ईशानं सर्वज्ञं श्रीकण्ठम् अहं वन्दे इत्यर्थः। एतावत्पर्यन्तम् अस्माभिः एकपदवृत्ततः आरभ्य षड्विंशत्यक्षर प्रतिपादं, षड्विंशत्यक्षराणि यदा भवन्ति तावत्पर्यन्तम् अस्माभिः बहूनि वृत्तानि अधीतानि. So we saw in the first chapter that the order of the vrittas that were given in Vritta Ratnakara, how did we go about it? We kept on building one upon one, right? So प्रतिचरणं एकैक अक्षर वृद्धिं कृत्वा नूतनं वृत्तम् अस्माभिः दृष्टम्। एवं रूपेण वयम् इदानीं
Samavritta Prakaranasya Ante Smaha. Almost at the end of Samavritta Prakarana, where we have seen different padyas starting from what was the first, I forgot the name of the first meter that anyway, so which was, just one akshara in one pada. Starting from that, we have come here. Now, after this, it is not a standard more than 26 aksharas in one pada. It becomes Dandaka. Dandaka is nevertheless poetry. Tatrapi गद्यस्य तत्र गद्यनिर्माणे कापि पद्धतिः नापेक्ष्यते. तत्र वर्णविन्यासः कथं भवेत् इत्यत्र नियमः अस्ति, परन्तु दण्डके अस्ति. अपि पठामः चेत् प्रायेण दण्डकः गद्यवत् भाति, परन्तु दण्डकनिर्माणे पैटर्न भवत्येव, परन्तु तत् साधारण पद्यवत् न भवति. कथं दण्डकस्य लक्षणं किं पठामः? यदिह न युगलं ततः सप्तरेफास्तदा चण्डवृष्टिप्रपातो भवेत् दण्डकः. अत्र चण्डवृष्टिप्रपातः इति दण्डकस्य नाम. लक्षणं किम् इति चेत् न युगलं ततः सप्तरेफाः. न युगलं नाम नगणद्वयम्. आदौ द्वे नगणे यदा भवतः नगणानन्तरं किं भवेत्? सप्तरेफाः नाम सप्तरगणाः भवेयुः चेत् आदौ नगणद्वयं तथा अनन्तरं सप्तरगणाः यदि भवन्ति तदा चण्डवृष्टिप्रपातः नाम दण्डकः भवेत्. एवं भवेत् चेत् कति अक्षराणि भवन्ति प्रतिपादं? न युगले षडक्षराणि भवन्ति. सप्तरगणाः भवन्ति चेत् 21 अक्षराणि भवन्ति खलु. तस्मात् प्रतिपादं तत्र 27 अक्षराणि, परन्तु तत्र क्रमः एषः एव. आदौ नयुगलं ततः सप्तरगणाः. एवं क्रमः दृश्यते चेत् सः दण्डकः चण्डवृष्टिप्रपाताख्यः दण्डकः इत्युच्यते. परन्तु दण्डकस्य साधारणनियमः कः? चण्डवृष्टिप्रपातः दण्डकविशेषः, न तु साधारणदण्डकः इत्यस्य लक्षणम् अस्ति. तत् किम्? प्रतिचरण विवृद्ध रेफास्युर अरुण अर्णव व्याल जीमूत लीलाकर दाम शंखादयः. एवं प्रतिचरण विवृद्ध रेफाः नाम प्रतिचरणं वयम् एकं रगणं योजयामः चेत् इदानीं प्रतिपादं 27 अक्षराणि भवन्ति. यत्र नगणद्वयम् आदौ भवति ततः सप्तरेफाः भवन्ति चेत् सः भवति चण्डवृष्टिप्रपाताख्यः दण्डकः. एवं रूपेणैव वयम् एकं रगणं योजयामः चेत् नाम वयं ततः 8 रगणाः भवन्ति चेत् सः दण्डकः अरुणः इति कथ्यते. अरुणः इति दण्डकस्य नाम भवति. ततः पुनः एकं रगणं योजयामः चेत् तत्रैव पुनः रगणमेकं योजयामः चेत् कति अक्षराणि भवन्ति? 27 अक्षराणि भवन्ति. अरुणाख्ये दण्डके 30 अक्षराणि भवन्ति. अर्णवाख्ये दण्डके 33 अक्षराणि भवति प्रतिपादम्. ततः व्यालाख्ये दण्डके 36 अक्षराणि भवन्ति प्रतिपादम्. एवं रूपेण चरणाः नाम पद्यस्य पादाः ये सन्ति ते विवृद्धरेखाः भवन्ति चेत् नाम you keep on adding one ragana to the pada, you get a new dandaka. And we have this can go on and on and on. This is just a list of udaharana.
I'm sorry. And if we keep on adding one ragana to the padya, we get newer dandakas called Arana, Arnava, Vyala, Jimuta, Leelakara, Uddama, Shankha, and so on. And then that is what this means. Praticharana vivriddha rephaha syuhu arna arnava vyala jimuta leelakara uddama shankadayaha. प्रचितक समभिधो धीरधीभिः स्मृतो दण्डको नद्वयादुत्तरैः सप्तभिर्यैः प्रचितक समभिधः प्रचितकः नाम कश्चन विशेषः दण्डकः अस्ति इति धीरधीभिः स्मर्यते इति अत्र वित्तरत्नाकराचार्यः वदति। प्रचितकः नाम एकः विशेषः दण्डकः अस्ति। प्रायेण दण्डके कः नियमः? आदौ नयुगलं भवेत्, ततः सप्तरेफाः मिनिमम भवति, सप्तरेफाः, सप्तरगणाः भवन्ति चेत् चन्दवृष्टिप्रपातः इति दण्डकस्य नाम भवति। ततः ऊर्ध्वमपि रगणाः भवन्ति चेत् तत्र दोषः नास्ति। एवं प्रतिचरणविवृद्धरेफाः विविधाः दण्डकाः भवन्ति। परन्तु प्रायेण सामान्यतया दण्डके नियमं किं? नगणद्वयं ततः रगणाः इत्येव दण्डकस्य नियमः। परन्तु प्रचितकः नाम एकः विशेषः दण्डकः अस्ति यत्र नद्वयादुत्तरैः सप्तभिः यैः अयं दण्डकः भवति। नगणानन्तरं नगणद्वयानन्तरं यदि सप्तयगणाः भवन्ति तदा प्रचितकः नाम दण्डकः भवति। So with this, we come to the end of Samavritta Prakarana. And so now we will go to our worksheet. Hope you have solved the worksheet and we can discuss it now. I will just share my screen. Hope it is visible. So we will start and I request you to raise your hands. So we will discuss the worksheet now. Anugata gamana shakuntala tarubhiriyam vanavasa bandhubhihi parabhrita virutam kalam yatha prativachanīkritamebhiridrisham. Kim vritam? Please raise your hands. You have solved. And Mary Bhagini. Namaste. Namaste. No, I solved them, but there are some things I could not understand. For example, in this 23, the number one. Okay, that is okay. We'll go one by one, Bhagini. Okay. I don't know if I can ask you after that when the others are going to speak. Anyway, in 23, I could not find the name of the... 23 will come later, Bhagini. I just want to... number one, which has 23 syllables. Yeah, have you found this out? What is this? I could not find it in the book or in the notebook. But I know it has 23 syllables. I found Nagana, Nagana, Ragana, Jagana. 23 syllables? 23 syllables, really? Pratipadam tatra. त्रयोविंशत्यक्षराणि सन्ति वा अस्मिन् वृत्ते? अनुमतगमना शकुन्तला. Just 11. So, do you find anything peculiar about this verse? Anumata, shouldn't we reach the end of the danda and count the syllables? No.
No, no, no. If you reach at the end of the danda, you will never get 4 padas. But a padya is Oh, supposed to have 4 padas, this right? is the confusion, because in some of them it was okay, in some of them I could not find it because of the long. I'll come back to you, Bhagini. No, no. Sridhar Mahodaya, Namaste. Namaste. I am Sridhar Bhatt here. Namaste. The first one is actually not Samavritta, it is Ardha Samavritta. 11 letters with Nana Rala Guru. And Samichinam. yeah, 12 is Naja. I wanted you to find out that it is Ardha Yeah. Samavritta. Second one is second line and fourth line is Naja Jara. This Vrittam is called Aparavaktram. Very nice. Ardha Sama Aparavaktram. I didn't know it was called Aparavaktram. I just wanted you to find out that Yeah, I verified Vrittaratnakara only, that it is given as Aparavaktram. अपरवक्त्रम् अपरवक्त्रं भवेत् अपरवक्त्रं बहु प्रसिद्धम् अर्धसमवृत्तं वर्तते अर्धसमवृत्तं वर्तते. धन्यवादः. The first and third line is Nana Rala Guru. Nana Ra Laghu Guru. Okay. Thank you Mahodaya. Second and fourth is Naja Jara. Yes, okay. Thank you. We'll go to the next verse. ग्रीवाभङ्गाभिरामं मुहुरनुपतति स्यन्दने दत्तदृष्टिः पश्चार्धेन प्रविष्टः शरपतनभयाद् भूयसा पूर्वकायम् दर्भैरर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः कीर्णवर्त्मा पश्योदग्रप्लुतत्वाद्वियति बहुतरम् स्तोकमुर्व्यां प्रयाति. किं वृत्तम्? सावित्री भगिनी नमस्ते. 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 श्रद्धरा अक्षराणि सन्ति. समीचीनं. श्रद्धरा एव. मृभ्नैर्यानां त्रयेण त्रिमुनि अतियुता श्रद्धरा. समीचीनं भगिनि, धन्यवादाः. इदमशिशिरैरन्तस्तापाद्विवर्णमणीकृसं निशि भुजन्यस्तापाङ्गप्रसारिभिरश्रुभिः अनभिलुलितज्याघाताङ्कं मुहुर्मणिबन्धनात् कनकवलयं स्रस्तं मया प्रतिसार्यते. किं वृत्तम्? रोहिता भगिनी नमस्ते. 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 एतस्य वृत्तस्य नाम हरिणी. हरिणी वृत्तं समीचीनं. प्रतिपादं कति अक्षराणि भवन्ति हरिण्यां? 70. 17 अक्षराणि भवन्ति. समीचीनं. हरिणी एव अस्य वृत्तस्य नाम हरिणी एव. धन्यवादाः. अग्रिमं पद्यं सानिन्दन्ति स्वानि भाग्यानि बाला बाहूत्क्षेपं क्रन्दितुं च प्रवृत्ता स्त्री संस्थानं चाप्सरस्तीर्थमारादुत्क्षिप्यैनां ज्योतिरेकं जगाम. सीतारामन् महोदय नमस्कारः. नमस्कारः. शालिनी. शालिनी एव. शालिन्याः लक्षणं किम्?
मकारः तकारः तकारः दो गुरु धन्यवादः धन्यवादः महोदय प्रतिपादम् अस्मिन् एकादशाक्षराणि भवन्ति शालिनी एव धन्यवादः अग्रिमं प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वती श्रुतमहतां महीयतां ममापि च क्षपयतु नीललोहितः पुनर्भवं परिगतशक्तिरात्मभूः विशालं भगिनी नमस्ते नमस्ते अतिरुचिरावृत्ता रुचिरा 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 इति नाम अस्ति अस्याः I don't know if it is also called अतिरुचिरा रुचिरा is the popular name कति अक्षराणि सन्ति प्रतिपादम् 13 अक्षराणि त्रयोदशाक्षराणि भवन्ति रुचिरायां समीचीनं धन्यवादाः धन्यवादः अग्रिमम् तीव्राघातप्रतिहततरुस्कन्धलग्नैकदन्तः पादाकृष्टव्रततिवलया सङ्गसञ्जातपाशः मूर्तो विघ्नस्तपस इव नो भिन्नसारङ्गयूथो धर्मारण्यं प्रविशति गजस्यन्दनालोकभीतः New hands going up, I will unmute them. Savitri Bhagini, namaste. This Mandakranta. 17 अक्षराणि 17 अक्षराणि सन्ति मन्दाक्रान्ता समीचीनं धन्यवादाः अग्रिमं पद्यम् इदमनन्यपरायणमन्यथा हृदयसन्निहिते हृदयं मम यदि समर्थयसे मदिरक्षणे मदनबाणहतोऽस्मि हतः पुनः रमणमूर्ति महोदय नमस्ते नमस्ते मैडम प्रियं वद इति मन्ये प्रियं वदावा नगणमन्यथा नगणं भगणं so is this not druta vilambitam I felt that this was druta vilambitam idamananyaparayanamanyatha druta vilambitam eva this is druta vilambitam mहोदय damananyapah yes yadi samarthayase madirekshane yeah please do cross check if I am wrong because I do not have the lakshanas with me right now but I am guessing this to be the druta vilambita so in case I am wrong anyone finds out please do let me know agre saramaha eshattvabhinav एषत्वामभिनवकण्ठशोणितार्थीं शार्दूलः पशुमिव हन्मि चेष्टमानम् आर्तानां भयमपनेतुमात्तधन्वा दुष्यन्तस्तव शरणं भवत्विदानीम् रोहिता भगिनी नमस्ते नमस्ते प्रहर्षिणी वृत्तः अतिजगति प्रहर्षिण्यामपि प्रतिपादं 13 अक्षराण्येव भवन्ति प्रहर्षिणी एव
अस्तु अग्रिमम् न खलु बाणः सन्निपात्योऽयमस्मिन् मृदूनि मृगशरीरे पुष्पराशाविवाग्निः क्व बत हरिणकानां जीवितं चातिलोलं क्व च निशितनिपाता वज्रसाराः शरास्ते and Mary Bhagini, namaste. Namaste. This is Malini. Yes, this is Malini. Panchadashaksharaणि bhavanti pratipadam. This is Malini. Okay, next one. Upodha shabdanarathangane mayah pravartamanam na cha drishyate rajah abhuta sparshataya niruddhatastavavatirnopi ratho na lakshyate. Sita Raman Mahoday. I'm seeing the same hands, so I am not. Vamshastha. 12 letters are there. Okay. Vamshastha. Vamshasthasya kim lakshanam? Upodha shabda. Jata jara. Jaganaga, taganaga, jaganaga, raganaga. अत्र कति अक्षराणि सन्ति? उपोढ शब्दानरथाङ्गने मयः. 12 letters, 12 letters, 12 letters. अक्षराणि सन्ति खलु? There are 13 aksharas, right? But Vamshastha, does it have 30? Vamshastha 12 letters, 12 letters has only. 12 only. Really? Upodha shabda na rathanga ne maya. Oh, 12 only. Okay. Upodha shabda. Oh, okay. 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 Sorry. Okay. So, and Jagana and Tagana, fine. Okay. Tagana is Antalaghu. Okay. Jagana, Tagana. You have, what is the Lakshana? Jatau, right? Jatau to Vamshastham. So, Jagana and Tagana. Okay. Okay. Dhanyavadaha. Next. Yada loke sukshmam rajati sahasa tadvipulatam yadhe vichinnam bhavati krita sandhanamiva tat prakritya yadvaktram tadapi samarekham nayanayorname dure kinchit kshanamapi na parshve rathajavad. Kim Vrittam, Bahu Prasiddham Vrittam idam. No new hands raised. Kumaraswamy Mahodaya, namaste. Namaste. Shikarini Vrittam. This is Shikarini. Saptadasha Aksharani Santi. Saptadashaksharani bhavanti pratipadam. Suprasiddham. Yada loke sukshmam. Dhanyavadaha. Primam. Yamunasaikat deshe gopavadhu jalakelau Kamsaripor gatilila chitrapada jagadavyat. Kim Vrittam. Visalam Bhagini, namaste again. Kim Vrittam. Namaste Bhagini. Okay. Rohita Bhagini, namaste again. Kim Vrittam. Namaste. Chitrapad. Chitrapada. Yes, it is Chitrapada. Chitrapada is comes under Anushtup Jati only. Okay. So we saw this, right? Chitrapada picha Lakshmir tam purusham najahati. Same.
कंसरिपोर् गतिलीला चित्रपदा जगदव्यात्। अस्तु अग्रिमम् काचिन्मुरारेर्वदनारविन्दं सङ्क्रान्तमालोक्य जलेन वोढा व्यक्तं सलज्जा परिचुम्बितुं तदर्थमेवाम्भसि निर्ममज्जा। New hands. Sridhar Mahoday. Namaste. This is Upajati. One first pada, second pada, third pada are Indravajra, and the fourth pada is Upendravajra. Okay. Right. How do you know that? Kachin. It starts with Dirgha, so it is Yeah. Indravajra. Tata ja guru tu. Vyaktam. Tat tadartha. And last line is Jata ja guru tu. Okay. Okay. Yes. Okay. This is Tata ja tu guru, Jata ja tu guru. Okay. Okay. Yes. Thank you. Dhanyavadaha. This is Upajati. Upajati. Then next one. देवसदोधकदम्बतलस्थ श्रीधर तावक नाम पदं मे कंठतले सुविनिर्गम काले स्वल्पमपि क्षणमेष्यति योगम्। सीतारामन महोदय नमस्ते। नमस्ते। दोटका दोधक वृत्तम 11 syllables. 11 syllables. Okay. धन्यवादः। या सृष्टि। नेक्स्ट वन। या सृष्टिस्रष्टुराद्या सुप्रसिद्धं श्लोकं शाकुन्तलस्य मङ्गलपद्यमिदम्। या सृष्टिस्रष्टुराद्या वहति विधिहुतं याह विर्या च होत्री ये द्वे कालं विधत्त श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। सुप्रसिद्धं पद्यमिदम्। No new hands raised. It is very easy. Seeing the number of syllables, one can say very easily. Visalam Bhagini, namaste. Sragdhara. Sudirgham asti khalu. प्रतिपादम् 21 अक्षराणि सन्ति। या सृष्टिस्रष्टुराद्या वहति विधिहुतं याह विर्या च होत्री। So Sragdhara is the longest meter that is usually found in Sahitya. After Sragdhara, the ones that we studied like Suvadana and others are not usually encountered, but Sragdhara is the longest possible padya that is usually found in Sahitya. Okay, so very easy to identify, 21 syllables. Longer the padya, more easy it is to identify the padya. At least for me, it works like that because these are, so Shardula Vikriditam, invariably we can identify. It's Shardula Vikriditam, Harini, Mandakranta, Shikharini, Sragdhara. And so these meters are very, very easy to identify. Okay, and I see very few hands. So maybe what we can do is tomorrow being the last class, what I am planning is I will do one recap of what we have learned so far in both the adhyayas, that is both in the first in the introductory chapter and in the Samavritta Prakarana, what we have learned so far. We will do one nice recap of the whole thing. And then maybe I will stop here the discussion of the worksheet and take some more time, and I will request you to at least work on the next few shlokas, and I want to see new hands raised tomorrow.
So we will stop here for today, but if there are any questions, I will take them now before closing the class. Are there any questions? Yes. Visalam Bhagini, you have some question? Or is it, had you raised earlier in order to respond to the worksheet? I'm not sure. Yes, Mata. Earlier. I answered the last one also, Mata, but very sorry. That time I could not unmute my thing. Okay, no problem. No problem.